तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। आवाहपुरुषाकारं शङ्खचक्रगदाधरं सहस्रशिरसं श्वेतं पतञ्जलिमुपास्महे। इदानीम् उद्योतनं द्रष्टव्यम्। यथा श्रुतं तावत् भाष्यं व्याचष्टे इति। तत्र अथवा किन्न एतेन इत्यस्ति। बुद्धिप्रतिभासः इति यः नित्यः पदार्थः वर्तते तं नित्यं पदार्थं मनसि कृत्य एवम् आह सिद्धे शब्दे अर्थे सम्बन्धे चेति इति। नाम लोकतः इत्यतः पूर्वं विद्यमानभाष्यस्य व्याख्यानस्य प्रदीपस्य च व्याख्यानम् उद्योतनं तद् वक्तव्यम्। त्रिधा नित्यत्वम् इति विषयः पूर्वम् उक्तः। प्रवाहस्तु तथैव अस्ति इति। यदा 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 शब्दः उच्चारितः तदा अर्थद्वारा बुद्धिरुपजायते इति कृत्वा बुद्धिप्रतिभासः अर्थः ग्राह्यः इति उक्तं पूर्वं पर्यटने। अतः प्रवाहनित्यत्वम् इति। तदेव उच्यते तद्भावस्तत्त्वम् इत्यस्य अर्थमाह बुद्ध्या इति। बुद्ध्या प्रतिभास्यते इति कर्मणि घञ् तदेव विवृणोति यदा यदा। नागेशेनापि एवमेव व्याख्यातम्। कर्मणि बुद्धिप्रतिभासः इत्यत्र कर्मणि घञ् इति। यद्यपि भासते इत्यस्ति चेत् तदानीम् अयम् अकर्मकः। तर्हि अकर्मकश्चेत् कर्मणि घञ् इति कथम्? अतः निजन्तस्य इदं रूपम् इति वक्तव्यम्।
भासयति इति चेत् सकर्मकः। एवञ्च निजन्तात् कर्मणि चेत् तदानीं बुद्ध्या प्रतिभास्यते। प्रतिभा नाम प्रकाशानुकूल व्यापारानुकूल व्यापारः। तदानीं तु कर्मणि प्रत्ययः सम्भवति। केवल भासते इति केवल धातोश्चेत् अयम् अकर्मकः, अतः कर्मणि लकारः न उत्पद्येत। बुद्ध्या प्रतिभास्यते, बुद्ध्या इति कर्तृतृतीया। एवञ्च बुद्ध्या प्रतिभास्यते इति कर्मणि घञि इति तदेव विवृणयति यदा यदा इति। अनेन कीदृशं नित्यत्वम् उक्तम्, अतः प्रवाहनित्यता इत्यर्थः फलति इति। यतः जातेः स्वरूपेण स्थितावपि प्रवाहः अनुवर्तमानः एव भवति। आश्रयाणां प्रवाहाणाम् आश्रयाणां प्रवाहस्तु अस्ति, नाम घटत्वं तथैव अस्ति चेदपि तद् घटत्वस्य आश्रयास्तु तथा भवन्त्येव तत्काले इति। अतः तत्र नित्यत्वं संगच्छते इति प्रवाहनित्यता इत्युच्यते। किमर्थम् इति चेत् घटोऽयम् इत्यादि व्यवहारः न विहिन्यते, न उच्छिद्यते। सः घटादिप्रवाहः नित्यः। आश्रयाणां घटत्वस्य आश्रयाणां प्रवाहः यः वर्तते सः नित्यः। जलकणानां प्रवाहः अस्ति, अतः सा नदी इति व्यवह्रियते। यः जलांशः पूर्वक्षणे आसीत् स एव जलांशः तत्र नास्ति, अग्रे अग्रे गच्छन् वर्तते जलीयः सः अंशः, तथापि नदी इत्येव उच्यते। एवञ्च आश्रयभूतानाम् अनित्यत्वेपि तदाश्रयाणां प्रवाहस्तु अस्ति इति कृत्वा तत्र यथा नदी इति व्यवहारः, तद्वत् घटत्वस्य आश्रयाः युगपत् सर्वे सर्वदा न भवन्ति चेदपि व्यक्त्यन्तरतया तु व्यक्तयः अन्यास्तु उपलभ्यन्ते इति कृत्वा तत्र नित्यत्वम् इति लभ्यते इति। अतः घटोऽयम् इत्यदि व्यवहारः तत्र भवति। यः घटः पूर्वम् आसीत् स एव इदानीं नास्ति चेदपि बुद्ध्या तु घटोऽयम् इति प्रत्यभिज्ञायाः स्वरूपमिदम्। एवं द्रव्यस्यापि प्रवाहरूपेण नित्यत्वं साधितम् इति सूचयन् आकृतौ नित्यत्वम् उत्पादयति आकृतौ चेति। नित्यानित्यत्व साधनाग्रहे प्रयोजनम् अस्माकं नैत्याः अथवा नित्यम् अनित्यत्वं च तेषां साधनं न क्रियते चेत् तदानीम् अस्माकं प्रयोजनं नास्ति। अतः नित्यत्वम् अनित्यत्वम् इत्यत्र विवादः अस्ति चेदपि यस्य पदार्थस्य नित्यत्वम् अस्ति तथा तं नित्यं पदार्थं मत्वा एवम् आकृतावपि क्लेशः नास्ति इति आकृतिस्तु नित्या इति। एवञ्च इदानीं पृच्छ्यते मूले कथं पुनर्ज्ञायते सिद्धः शब्दः अर्थः सम्बन्धश्चेति। सिद्धः शब्दः अर्थः सम्बन्धः इति एतेषां सर्वेषामपि अत्र नित्यत्वम् इत्युक्तं, नाम शब्दः नित्यः, अर्थः नित्यः, सम्बन्धः नित्यः इति। इदं कथम् अवगम्यते इत्यत्र उच्यते लोकतः। ये लोके अर्थम् उपादाय शब्दान् प्रयुञ्जते तान् अर्थान् उपादाय नैषां निर्वृत्तौ यत्नं कुर्वन्ति। ये पुनः कार्याः भावाः निर्वृत्तौ तावत् तेषां यत्नः क्रियते।
तद्यथा घटेन कार्यं करिष्यन् कुम्भकारकुलं गत्वा आह कुरु घटं कार्यमनेन करिष्यामि न तद्वत् शब्दान् प्रयुयुक्षमाणः वैयाकरणकुलं गत्वा आह कुरु शब्दान् प्रयोक्ष्ये इति तावत्येव अर्थमुपादाय शब्दान् प्रयुञ्जते। यतः शब्दाः नित्याः इति कथं ज्ञातम् इत्युक्ते नित्यानां पदार्थानां निर्वृत्तिं प्रति उपलब्धिं प्रति यत्नः न क्रियते लोके। अनित्याः ये पदार्थाः तेषां पदार्थानाम् उपलब्धिं प्रति निर्वृत्तिं प्रति यत्नः क्रियते। घटेन कार्यं कर्तुम् इच्छन् कुम्भकारकुलं गत्वा घटं कुरु अनेन कार्यं करिष्यामि। तद्वत् वैयाकरणकुलं गत्वा शब्दान् कुरु अहं प्रयोक्ष्ये इति न वदन्नस्ति। अतः एतेषां शब्दानां नित्यत्वम् एवं अर्थानामपि नित्यत्वं तत्सम्बन्धानामपि नित्यत्वम् इति। अन्यथा कार्येषु वस्तुषु लोकव्यवहारः अन्यथा नित्येषु कार्येषु वस्तुषु अनित्येषु वस्तुषु अन्यथा व्यवहारः वर्तते। कथं वर्तते इत्युक्ते तेषाम् उपलब्धिं प्रति यत्नं कृत्वा तान् पदार्थान् उपलभ्य तैः व्यवहारः क्रियते घटादिषु। यथा ते सर्वदा नित्याः न व्यक्तिभूताः। प्रवाहरूपतया नित्यत्वं कथम् उच्यते चेदपि तावत्यः व्यक्तयः सर्वदा नोपलभ्यन्ते। तत्तत् कारणे कारणसामग्रीवशात् कारणसामग्री सन्निधानवशात् एव ताः व्यक्तयः उपलभ्यन्ते। अतः अनित्येषु अन्यथा व्यवहारं कुर्वन्ति एवं नित्येषु अन्यथा व्यवहारं कुर्वन्ति। नित्येषु तेषाम् उपलब्धिं प्रति यत्नं विना कुतः नित्याः इति कृत्वा ते तु सर्वदा सन्ति एव। शब्दः नित्यः इति। अतः विद्यमानमेव शब्दं प्रयुञ्जानाः वर्तन्ते लोकाः। शाब्दश्च व्यवहारः अनादिवृद्धव्यवहारपरम्परा व्युत्पत्तिपूर्वकः इति शब्दादीनां नित्यत्वम्। अयं शाब्दः व्यवहारः अनादिवृद्धव्यवहारपरम्परया यथा पूर्वमासीत् तद्वदेव इदानीमपि अस्ति। इदानीं यथा अस्ति एवमेव इतः परमपि भविष्यति। मित्रशब्दः नपुंसकलिङ्गे सुहृद्वाची, मित्रशब्दः पुल्लिङ्गे सूर्यवाची, एवं दारशब्दः पुल्लिङ्गे अस्ति भार्या इत्यर्थः। अतः ये ये शब्दाः येषु येषु अर्थाः प्रयुक्ताः ते ते शब्दाः तेषु तेषु अर्थेषु एवं प्रयुक्ताः वर्तन्ते प्रयुज्यमानाः वर्तन्ते। एवमेव इतः परमपि तथैव प्रयोक्ष्यमाणाः अपि भविष्यन्ति ते शब्दाः तेषु अर्थेषु। अतः अनादि व्यवहारः वर्तते इति। अनादिवृद्धव्यवहारपरम्परा अस्ति। अतः तथा परम्परा व्युत्पत्तिपूर्वकः इति कृत्वा शब्दानां नित्यत्वम् इति उच्यते। शब्दानामेव न शब्दादीनाम् इत्युक्ते शब्दानाम् अर्थानाम् एवं तेषां सम्बन्धानां च। घटादयस्तु अर्थक्रियार्थिभिः अन्यतः आनीयन्ते। अर्थक्रियार्थिभिः नाम खम्बुग्रीवादिमद्रूपः यः अर्थः तेन अर्थेन क्रियां जलाहरणादिक्रियां ये अर्थयमानाः भवन्ति, ये अर्थयन्ते कार्यार्थिनः नाम आहरणरूप
क्रियार्थिनः तैः अर्थिभिः आनीयन्ते घटाः, अन्यतः आनीयन्ते। कुम्भकारादिकुलं गत्वा ततः आनीयन्ते, किन्तु वैयाकरणकुलं गत्वा शब्दाः नानीयन्ते, विद्यमानाः एव सर्वे शब्दाः। अतः घटादयस्तु अर्थक्रियार्थिभिः अर्थेन क्रियाम् अर्थयन्ते। नाम घटशब्दवाच्य अर्थेन कम्बुग्रीवादिमद्रूपेण अर्थेन क्रियां कर्तुं ये इच्छन्ति तैः ते घटादयः अन्यस्मात् प्रदेशात् आनीयन्ते। उत्पादविनाशयुक्ताश्च उपलभ्यन्ते, ते च घटाः उत्पत्तिवन्तः एवं विनाशवन्तश्च, अत एव अन्यस्मात् ते आनीयन्ते। ते च घटादयः पदार्थाः लीयन्ते अन्यत्र च तत्र वा। नैवं शब्दादयः, शब्दादयः तथा नानीयन्ते। तावत्येव अर्थमिति, बुद्ध्या वस्तु निरूप्य इत्यर्थः। तावत्येव अर्थमादाय इत्युक्ते बुद्ध्या वस्तु निरूप्य एवं तत्र व्यवहारः क्रियते। किन्तु शक्तिग्रहस्तु अपेक्षते। बुद्ध्या निरूप्य इत्युक्ते तत्र शक्तिग्रहोपायाश्च बहवः वर्तन्ते, व्याकरणोपमानकोशार्थवाक्याद्व्यवहारतश्च। शब्दादीनां नित्यत्वमिति उद्योते व्याकरण अनिष्पाद्यत्वम् इत्यर्थः। शब्दादीनां नित्यत्वम् इत्युक्ते एतद् नित्यत्वं व्याकरणेन निष्पाद्यं न। यतः पाणिनेः रचनातः पूर्वमपि एते शब्दाः आसन्, अतः व्याकरण अनिष्पाद्यत्वम् उच्यते नित्यत्वम्। तावत्येव वैयाकरणकुलम् आगत्वा एव बुद्ध्या निरूप्य शब्दान् प्रयुञ्जते लोकाः। अतः शब्दस्य निवृत्तिं प्रति उपलब्धिं प्रति यत्नः न क्रियते। व्याकरणसाध्यं न नित्यत्वम् इत्याशयः। नायम् इति उच्यते इदानीं। नायम् इत्युक्ते यदि तर्हि लोकेषु इत्यस्ति खलु। अत्र नायम् इति कर्मधारयसमासः नियोगस्थले इति उच्यते। नायम् इति उद्योतने ननु तद्धितार्थाभावेऽपि तद्धितप्रयोगे अपशब्दत्वं स्यात्, अतः नायम् इति। एतत्तु अग्रे आगमिष्यति। नायम् अपशब्दः इति। अतः इदं न व्याख्यातम्।
यदि तर्हि लोकः येषु प्रमाणं किं शास्त्रेण क्रियते? यदि लोकः प्रमाणं भवति, लोकतः एव शब्दानाम् अर्थानां सम्बन्धानां नित्यत्वं ज्ञायते चेत् तदानीं शास्त्रं किमर्थं वर्तते इति प्रश्नः। इत्युक्ते लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः, लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः क्रियते। किमिदं धर्मनियमः? धर्माय नियमः धर्मनियमः, धर्मार्थो वा नियमः धर्मनियमः, धर्मप्रयोजनो वा नियमः धर्मनियमः, सः क्रियते इति। नाम लोकतः इति उभयान्वयी। शब्दार्थसम्बन्धः लोकतः ज्ञातश्चेत् सिद्धः इति लब्धश्चेत् लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः। अत्र भाष्यकारेण सम्भवन्तीमपि एकवाक्यताम् अनाश्रित्य वाक्यत्रयं स्थापितम्। सिद्धे शब्दार्थसम्बन्धे लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति एकवाक्यता कर्तुं शक्यते। तथापि वाक्यत्रयं स्थापितम् इति। सिद्धे शब्दार्थसम्बन्धे शास्त्रं प्रवृत्तमेकम्, शास्त्रं प्रवृत्तम् इति एकं प्रथमं वाक्यं। सिद्धे शब्दार्थसम्बन्धे शास्त्रं प्रवृत्तम्। शब्दे अर्थे सम्बन्धे सिद्धे नित्ये एतत् शास्त्रं प्रवृत्तम्। कथं ज्ञायते इति प्रश्ने लोकतः इति द्वितीयं। लोकतः तद् ज्ञातम्। लोकतः इत्यस्य आवृत्य पुनः लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति तृतीयं वाक्यम्। वस्तुतः पूर्वोक्तया रीत्या सिद्धे शब्दार्थसम्बन्धे लोकतो अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इति कृत्वा शब्दार्थसम्बन्धस्य लोकतः सिद्धत्वात् अर्थप्रयुक्ते शब्दप्रयोगे अनेन शास्त्रेण धर्मनियमः क्रियते, धर्माय नियमः क्रियते। एते एव शब्दाः प्रयोक्तव्याः इति। एवम् एकवाक्यता अपि तत्र कर्तुं शक्या, किन्तु विस्पष्टप्रतिपत्त्यर्थं त्रीणि वाक्यानि कल्पितानि। तत्र लोकतः इत्यस्य आवृत्तिः कर्तव्या। अतः लोकतः शब्दार्थसम्बन्धे सिद्धे लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः। शब्दप्रयोगः इति प्रयोगग्रहणेन प्रयोगात् धर्मः न तु ज्ञानमात्रात् इत्युक्तं भवति। अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इत्यत्र प्रयोगः इति गृहीतः। प्रयोगः इति प्रयोगशब्दः वर्तते। अतः ज्ञानमात्रेण धर्मः इति न, किन्तु प्रयोगेण इति सूचितम् इति। अर्थेन आत्मप्रत्यायनाय प्रयुक्तः अर्थप्रयुक्तः। अर्थः एवं चिन्तयति, अहं प्रत्यायितो भवेयम् इति। अतः अर्थेन आत्मप्रत्यायनाय, स्वस्य अर्थस्य प्रत्यायनाय प्रयुक्तः इति। नाम अयमर्थः ज्ञायताम् इति। वस्तुतः अर्थेन इत्युक्ते अर्थः तथा चिन्तयति इति न, किन्तु तत् अर्थविषयकज्ञानवान् यः शब्दः सः प्रयुज्यते। धर्मनियमः इति चतुर्थ्या तादर्थ्यं प्रतिपाद्यते। अत्र धर्मनियमः इत्यस्ति। वस्तुतः एतानि वाक्यानि धर्माय नियमः, धर्मार्थो वा नियमः, धर्मप्रयोजनो वा नियमः इत्यत्र चतुर्थ्या तादर्थ्यं प्रतीयते। वस्तुतः विग्रहस्तु षष्ठ्यन्तेनैव धर्मस्य नियमः इति।
सम्बन्धार्थे षष्ठी स च सम्बन्धः कीदृशः इत्युक्ते एवं बहुरूपः। अतः धर्माय नियमः धर्मनियमः इति न, धर्मस्य नियमः इति सम्बन्धार्थे एव। स च सम्बन्धः बहुधा वर्तते इति कृत्वा एवं तद्विवरणं स एव सम्बन्धः कथमस्ति इत्युक्ते धर्माय नियमः धर्मप्रयोजनः नियमः धर्मार्थः नियमः इति कृत्वा एवं बहुधा सः अर्थः उच्यते। एतावता चतुर्थ्यन्तं प्रदर्श्यते चेदपि तद् विग्रहवाक्यं न, षष्ठ्यन्तविग्रहेण लब्धफलितार्थकथनं तत्। चतुर्थ्या तादर्थ्यं प्रतिपाद्यते, सम्बन्धसामान्ये तु षष्ठीं विधाय समासः कर्तव्यः। सम्बन्धसामान्यतया अत्र षष्ठी स्वीक्रियते। यद्यपि अल्विधिः इति उच्यते, अलाविधिः अल्विधिः अलः परस्य विधिः अल्विधिः अलः स्थाने विधिः अल्विधिः अलिपरे विधिः अल्विधिः, तर्हि विग्रहस्तु कथम्? अल्विधिः इत्युक्ते अलः विधिः अल्विधिः इति सम्बन्धसामान्यषष्ठ्या समासः। तत्र स च सम्बन्धः कीदृशः इत्युक्ते अलाविधिरूपः, अलः परस्य विधिः, अलः स्थाने विधिः, अलिपरे विधिः, एवं स एव सम्बन्धः, अलासः सम्बन्धः विधेः, एवं बहुरूपः उच्यते। अतः अल्विधिः इत्यत्र अलः विधिः अल्विधिः इति षष्ठ्यन्तेन उच्यते। स च सम्बन्धरूपः। ते च सम्बन्धाः चतुर्थः वर्तन्ते। अतः चतुर्णां मध्ये अलः स्थाने विधिः अल्विधिः इति इत्यत्र या षष्ठी वर्तते सा षष्ठी तु स्थानषष्ठी। अतः स्थानषष्ठ्यन्तेन विग्रहः नात्र, किन्तु सम्बन्धसामान्यषष्ठ्यन्तेन विग्रहः तत्र, अत्र नाम तत्र अल्विधिः इत्यत्र। तद्वद् अत्रापि सम्बन्धसामान्यषष्ठी विधीयते। अतः धर्माय नियमः इति फलितार्थकथनं। तत्र यथा अलाविधिः अल्विधिः इति फलितार्थकथनम्। तन्त्रेण सर्वेपि विग्रहाः अभिप्रेताः इत्यपि वक्तुं शक्यते, किन्तु तन्त्रम् इति न, सम्बन्धसामान्यषष्ठी, सम्बन्धसामान्ये षष्ठी, ते च सम्बन्धाः बहुरूपाः इत्यपि कश्चित् प्रकारः। चतुर्थी समासस्य प्रकृतिविकारभाव एव विधानात्। किमर्थम् इत्युक्ते अत्र चतुर्थ्यन्तेन अयं न विग्रहः इति किमर्थमुच्यते इत्युक्ते चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः इत्यत्र तदर्थे इत्युक्ते तदर्थ इत्यत्र समासः, युपायदारु युपदारु, चतुर्थ्यन्तार्थाय यद्वर्तते तेन सह चतुर्थ्यन्तं समस्यते। युपार्थं यद्वर्तते दारु तत् चतुर्थ्यन्तेन युपाय इत्यनेन समस्यते। अतः युपाय दारु युपदारु इति। एवं तु चतुर्थ्यन्तार्थं यद्वर्तते तत् प्रकृतिः भवति, चतुर्थ्यन्तं यद्भवति, चतुर्थ्यन्तं भवति इत्युक्ते चतुर्थ्यन्तवाच्यं यद्भवति तद्विकृतिर्भवति। अतः प्रकृतिविकृतिभावः अस्ति चेदेव तदर्थशब्देन प्रकृतिविकृतिभाव एव गृह्यते। कुतः? बलिहितसुखरक्षितज्ञापकात्। तत्र भूतेभ्यः बलिः इत्यत्र बलिः भूतार्थाः भूतार्था इत्यस्ति चेदपि भूताः एवं बलिः इत्यनयोः मध्ये प्रकृतिविकृतिभावः नास्ति। यूपः दारु इत्यनयोर्मध्ये दारु प्रकृतिः यूपः विकृतिः। तद्वत् बलिः प्रकृतिः भूतानि विकृतिः, एवं तत्र नास्ति। अतः अत्र तत्र पुनः विधानात् अत्र तु तादर्थ्यं स्वीक्रियते, नाम प्रकृतिविकृतिभावः स्वीकर्तव्यः इत्युक्तम्।
इदानीं धर्मार्थः नियमः, धर्माय नियमः इत्यादिषु धर्मनियमः इति उच्यते चेत् तदानीं नियमः इति प्रकृतिः, धर्मः इति विकृतिः इति वक्तव्यम्। तदानीं प्रकृतिविकृतिभावः इति वक्तुं शक्यते, किन्तु तथा नास्ति। नियमः प्रकृतिः एवं धर्मः विकृतिः, एवञ्च नियमेन धर्मः इति तथा वक्तुं न शक्यते। धर्मस्तु सर्वदा भवत्येव, अतः प्रकृतिविकृतिभावः अत्र नास्ति। एवञ्च चतुर्थी समासस्य प्रकृतिविकृतिभावे विकारभावे एव विधानात् अत्र चतुर्थ्यन्तेन न समासः, किन्तु फलितार्थकथनं तावत्। धर्मार्थः इति धर्मार्थत्वात् नियमः एव धर्मशब्देन अभिधीयते। धर्मार्थत्वात् यः वर्तते सः धर्मः इति उच्यते, तादर्थ्यं प्रतीयते। तादर्थ्यम् इति नाम धर्माय धर्मार्थत्वात् अस्ति इति कृत्वा नियमः अपि धर्मः इति उच्यते। यथा क्रिया नाम फलोत्पत्त्यवयवहितपूर्वक्षणे विद्यमानः यः अस्ति सः एव क्रिया, सः व्यापारः एव क्रिया। यतः यदि 10 व्यापाराः सन्ति इति चिन्तयामः, 10 फुत्कारः अधिश्रयणम् अधश्रयणम्, तदानीं दशमेन व्यापारेण फलं जायते। एवञ्च वस्तुतः विक्लित्यजनकत्वं, विक्लित्यनुकूलव्यापारः, अनुकूलत्वं जन्यजनकभावः इति उच्यते। एवञ्च दशमेन व्यापारेण विक्लित्तिर्जायते चेत् फलजनकत्वं वस्तुतः विक्लित्यनुकूलत्वं वस्तुतः दशमे व्यापारे अस्ति। तर्हि पूर्वव्यापाराः व्यापाराः न वा इत्युक्ते तादर्थ्यात् तदर्थत्वम्, नाम विक्लित्तिजनकदशमव्यापारार्थत्वात् एतेपि व्यापाराः इति उच्यते। तादर्थ्यात् तदर्थत्वम् इति उच्यते। तद्वदत्रापि धर्मार्थत्वात् धर्मार्थः यः नियमः वर्तते सः तादर्थ्यात् धर्मः इति उच्यते। धर्मार्थत्वात् नियमः एव धर्मशब्देन अभिधीयते। विक्लित्यर्थः यः दशमव्यापारः तद्दशमव्यापारार्थत्वात् एतेपि व्यापाराः इति उच्यन्ते, नाम विक्लित्तिजनकाः इति उच्यन्ते। वस्तुतः विक्लित्तिजनकत्वम् एतेषु नास्ति। प्रथमव्यापारस्य द्वितीयव्यापारजनकत्वं, द्वितीयव्यापारस्य तृतीयव्यापारजनकत्वम्, एवमेवमेवं दशमव्यापारस्य विक्लित्तिजनकत्वम् इत्यस्ति चेत् वस्तुतः विक्लित्यनुकूलत्वं विक्लित्तिजनकत्वं दशमव्यापारस्य वर्तते, ततः परमेव विक्लित्तिः। किन्तु दशमव्यापारः आकस्मिकतया न भवति इति कृत्वा तद्व्यापारार्थत्वात् एतेपि व्यापारपदेन व्यवह्रियन्ते। फुत्कारः अधिश्रयणम् अधश्रयणम् एते। तद्वदत्रापि धर्मार्थत्वात् नियमः एव धर्मशब्देन उच्यते। अतः अत्र कर्मधारयः समासः। धर्मश्चासौ नियमः धर्मनियमः, नाम धर्मस्य नियमः इत्यत्र विग्रहवाक्यं सम्बन्धसामान्ये कृत्वा ततः परम् उच्यमानेषु अर्थेषु धर्मश्चासौ नियमः, धर्मनियमः। धर्मः नियमः कथं भवति? धर्मार्थत्वात्।
धर्मप्रयोजनः इति लिङ्गादिविषयेण नियोगाख्येन धर्मेण प्रयुक्तः इत्यर्थः। लिङ्गादिविषयेण नियोगाख्येन नियोगः क्रियते भृत्यादेः प्रेषणं प्रवर्तना नाम प्रवृत्त्यनुकूलो व्यापारानुकूलो व्यापार प्रवृत्त्यनुकूलो व्यापारः भृत्ये वर्तते तदनुकूलो व्यापारः तत्प्रयोक्तरे वर्तते। अतः लिङ्गादिविषयेण नियोगाख्येन धर्मेण प्रयुज्यते प्रयुक्तः अतः धर्मप्रयोजनः इति त्रेधा अर्थः उक्तः। ननु सकृदन्वितस्य लोकतः इत्यस्य पुनः अर्थप्रयुक्ते इत्यनेन अन्वयः कथम्? लोकतः सिद्धे शब्दे अर्थे सम्बन्धे इति पूर्वम् उक्तम्। लोकतः इति पूर्वान् अन्वितं चेत् तत् सकृत् प्रयुक्तं चेत् तस्य पुनः लोकतः अर्थप्रयुक्ते इति अत्र कथम् आनयनम्? सः कथं सम्बध्येत? आवृत्त्या वार्तिके च एकवाक्यतया एव अन्वयः प्रतीयते अतः अत्रेति। यतः सिद्धे शब्दार्थसम्बन्धे लोकतः अर्थप्रयुक्ते इत्येवमस्ति। एतत् लोकतः अर्थप्रयुक्ते इत्यस्ति चेत् तदानीं लोकतः शब्दार्थसम्बन्धे ज्ञाते अर्थप्रयुक्ते शब्दप्रयोगे धर्मशास्त्रेण धर्मनियमः क्रियते इति उच्यते। तदानीम् एकवाक्यता प्रतीयते। तथापि वाक्यत्रयम् आश्रितम् इति अत्र इत्युक्तम्। वाक्यत्रयं स्थापितम् इति अत्र भाष्यकारेण अनाश्रित्य इति न्यूनतापरिहाराय इत्यर्थः। यतः तदानीं सिद्धे शब्दार्थसम्बन्धे लोकतः नाम लोकतः शब्दार्थसम्बन्धे सिद्धे अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः इत्यत्र इदानीं लोकतः इति नास्ति चेत् तदानीं न्यूनता। अतः वाक्यभेदं कृत्वा आवृत्तिं कृत्वा लोकतः अर्थप्रयुक्ते शब्दप्रयोगे इति वक्तव्यम्। नो चेत् यथा कथञ्चित् अर्थप्रयुक्ते शब्दप्रयोगे इत्युक्ते दशिदाडिमानि षडपूपाः इति तस्यापि एवं शास्त्रविषयत्वं स्यात्। तद् निरर्थकवाक्यम् इत्युच्यते। तस्य अन्वाख्यानम् अत्र न क्रियते। दशदाडिमानि षडपूपाः इति यद् निरर्थकवाक्यं नाम अर्थवतां पदानां समूहः यः निरर्थकः। दश तस्य अर्थः अस्ति, दाडिमानि तस्य अर्थः अस्ति, षट् अर्थः अस्ति, अपूपाः अर्थः अस्ति, किन्तु अर्थवताम् एतेषां समूहः दशदाडिमानि षडपूपाः इति यद् समूहरूपं वर्तते तस्य तु अर्थः नास्ति इति उच्यते। एवञ्च खण्डशः अर्थप्रयुक्तत्वमस्ति इति कृत्वा तस्यापि शास्त्रविषयता स्यात्। इदानीं तु लोकतः अर्थप्रयुक्ते शब्दप्रयोगे इति चेत् तदानीं लोकतः तस्य वाक्यस्य सर्वैः जनैः प्रयोगः नास्ति। सः मूढः इति कृत्वा तथा मूढस्य मूढेतरस्य च कः भेदः इत्युक्ते पूर्वोक्तस्य इदानीम् उच्यमानस्य च सम्बन्धः सङ्गतिर्भवति सामान्यजनेन उच्यमाने वाक्ये। मूढस्य तु सः सम्बन्धः न भवति। सोऽपि वदन् अस्ति दशदाडिमानि षडपूपाः, किन्तु पूर्वोत्तरसङ्गतिः पूर्वोत्तर पदार्थानां सङ्गतिः नास्ति। अतः तथाविधानां वारणार्थं लोकतः अर्थप्रयुक्ते इति वक्तव्यम्। एतत्तु आवृत्तिं वाक्यभेदं विना न सम्भवति इति कृत्वा तत्र न्यूनता इति वदन् अस्ति। न्यूनतापरिहाराय इत्यर्थः।
लोकतः इत्यस्य च लोकव्यवहारतः इत्यर्थः। लोकव्यवहारतः अर्थप्रयुक्ते शब्दप्रयोगे, लोकतः शब्दप्रयोगे सिद्धे अर्थनिमित्तकतया। एवं शास्त्रेण धर्मनियमः क्रियते। अर्थज्ञानप्रयोजनेन कृतः, अर्थप्रयुक्त इत्युक्ते अर्थज्ञानप्रयोजनेन कृतः इति, परस्य विशिष्टार्थबोधः भवतु इति शब्दः प्रयुज्यते। इतरस्य श्रोतुः प्रयोगेण आविर्भूतशब्दज्ञानेन अर्थज्ञानादिति भावः। यतः प्रयोगेण आविर्भूतशब्दज्ञानेन एव अर्थस्य ज्ञानं भवति, अर्थविषयकज्ञानं भवति। अतः परस्य विशिष्टार्थबोधः भवतु इति कृत्वा एव शब्दः प्रयुज्यते, अर्थनिमित्तकतया एव प्रयुज्यते। यतः परस्यापि एतद्विषयकज्ञानं जायताम् इत्याशयेन एव शब्दः प्रयुज्यते। अतः प्रयोगेण आविर्भूतशब्दज्ञानेन अर्थज्ञानं परस्य भवति इति कृत्वा प्रयोगेण आविर्भूतशब्दज्ञानेन अर्थज्ञानात् इत्युक्त्वा। एवं प्राप्तशब्दप्रयोगे शास्त्रेण अस्य इयं प्रकृतिः अयं प्रत्ययः इत्यादि प्रकृत्यादि विभागज्ञानद्वारा गवादयः एव प्रयुक्ताः धर्मजनकाः न गाव्यादयः इति नियमः क्रियते इत्यर्थः। एवं प्राप्तशब्दप्रयोगे इत्युक्ते लोकतः यः लोकव्यवहारतः प्राप्तः यः शब्दप्रयोगः सः कथञ्चित् ज्ञातः, किन्तु लोकतः प्राप्तिः साधुशब्दानामेव न अपशब्दानामपि अस्ति। यतः अपशब्दानामपि स्वातन्त्र्येण अर्थबोधकत्वम् उच्यते। अतः गावी इत्यादयः अपि लोके सन्ति। तदानीं शास्त्रेण अस्य इयं प्रकृतिः अयं प्रत्ययः गौः इत्युक्ते तत्र गो इति प्रकृतिः सु इति प्रत्ययः, गो इत्यत्र गम् इति प्रकृतिः डौ इति प्रत्ययः इति कृत्वा प्रकृतिप्रत्ययविभागः क्रियते। अतः गोशब्दः एव साधुः, नाम गौः इत्येव साधुः। गावी इति गौः इत्यर्थे असाधुः इति नियमः क्रियते। नियमः क्रियते इत्युक्ते कोऽर्थः? प्रकृतिप्रत्ययमात्र कल्पनमस्ति चेत् तेन कः नियमः? अतः प्रकृतिप्रत्ययादिकल्पनेन कल्पनामात्रेण नियमः इति न, किन्तु अर्थापत्तिमूलकवाक्यान्तरमपि कल्पनीयम्। इत्युक्ते स एव प्रयोक्तव्यः, गो नाम गो इति प्रकृतिः, सु इति प्रत्ययः, गौः इति शब्दः, स एव साधुः, तेनैव धर्मः, स एव प्रयोक्तव्यः इति धर्मपर्यन्तम् अपि नियमः कर्तव्यः। तेन नियमः इत्युक्ते कोऽर्थः इत्युक्ते गोशब्दः प्रयुक्तः एव धर्मं जनयति, गावीशब्दः प्रयुक्तः धर्मं न जनयति इति तावत्पर्यन्तमपि शास्त्रस्य कार्यं वर्तते। प्रयोगेण इति प्रयोगशब्ददर्शनात् प्रयोगेणैव धर्मः। अतः तावत् तदर्थं यावन्ति वाक्यानि अपेक्षितानि तानि सर्वाण्यपि कर्तव्यानि। अतः एकः स्थाने यण् भवति, स एव साधुः, स एव प्रयोक्तव्यः, तेनैव धर्मः, प्रयोगेणैव धर्मः इति सर्वत्रापि शास्त्रस्य वाक्य कल्पनीयम्। यतः धर्मः भवति इति शास्त्रकारैः उक्तत्वात् यावत्पर्यन्तं सः धर्मः सिद्ध्यति तावत्पर्यन्तं वाक्यानि यावन्ति अपेक्ष्यन्ते तावन्ति सर्वाण्यपि वाक्यानि कल्पनीयान्येव भवन्ति। एवञ्च गवादयः एव प्रयुक्ताः धर्मजनकाः न गाव्यादयः इति नियमः क्रियते इति तात्पर्यम्। विधानादिति चतुर्थीय विग्रहः चतुर्थ्यन्तेन विवरणं दृश्यते चेदपि विग्रहवाक्यं न दत्तं, यतः प्रकृतिविकृतिभावे एव समासः। तादर्थ्यस्य
षष्ठ्यर्थत्वबोधनाय तु एवं प्रयोगः इति भावः। तादर्थ्यस्य षष्ठ्यर्थत्वबोधनाय तु एवं प्रयोगः, तादर्थ्यं षष्ठ्यापि प्रतीयते। वस्तुतः षष्ठ्यर्थः सम्बन्धः, स च सम्बन्धः एवं रूपः अस्ति इति। तथा तादर्थ्यमपि षष्ठ्या बोध्यते। यतः सम्बन्धाः इत्युक्ते बहवः सम्बन्धाः वर्तन्ते, 100 षष्ठ्यर्थाः यावन्तो वा। तिङ्प्रत्ययवाच्या संख्या समानप्रत्ययोपात्तत्वात् कर्तरे अन्वयति इति उच्यते। इत्युक्ते संख्या स्व आश्रयसम्बन्धेन, स्व आश्रयत्वसम्बन्धेन स्वं संख्या तस्य आश्रयः कर्ता, अतः तत्रैव अन्वयति इति। आश्रयाश्रयीभावः, आश्रयः कर्ता, आश्रयी आश्रयिणी संख्या इति समानप्रत्ययोपात्तत्वात् इति उच्यते। सोऽपि कश्चित् सम्बन्धः आश्रयाश्रयीभावः। एवमेव नागेशः वदति संख्या व्यापारे अन्वयति। तत्र तर्हि स्वाश्रय समवेतत्वसम्बन्धेन स्वं संख्या स्वाश्रयः कर्ता, तत्र समवेता क्रिया व्यापारः धात्वर्थः। अतः बहुविधाः सम्बन्धाः वर्तन्ते, अतः स्वाश्रय समवेतत्वसम्बन्धः इति उच्यते। वाच्यवाचकभावसम्बन्धः एवं बहुविधाः सम्बन्धाः सन्ति, अतः तादर्थ्यमपि सम्बन्धः कुतः न भवति। अतः षष्ठ्यर्थत्वबोधनाय तु एवं प्रयोगः। तर्हि तथैव कर्तव्यं खलु, यस्ततया एव प्रयोगः कर्तव्यः खलु, शास्त्रेण धर्माय नियमः क्रियते इति। चतुर्थी इति योगविभागः न भाष्यारूढः, किन्तु चतुर्थी इति योगविभागः अस्ति खलु इति चेत् सः भाष्ये नास्ति इति। योगविभागाभावे नाम प्रकृतिविकृतिभावः नास्ति चेदपि समासः योगविभागेन भवतु इति चेत् सः योगविभागः भाष्यकारैः न। सुप्सुपा इति समासः इत्यपि अगतिकगतिः इत्येवं व्याख्यातम्। तर्हि सुप्सुपा इति सहसुपा इत्यत्र योगो विभज्यते इति चेत् तत्रापि अगतिकगतिः एव। तर्हि इदानीम् अगतिकगतित्वं नास्ति वा इत्युक्ते तादर्थ्यं चतुर्थ्यन्ते स्फुटतया ज्ञायते, किन्तु सम्बन्धः इत्युक्ते षष्ठ्या स्वपि ग्रहीतुं शक्यते। विशेषणविशेष्यभावः अस्ति, यत्र तु केवलविशेषणविशेष्यभावः भवति तत्र तु षष्ठी न भवति। विशेषणविशेष्यभावः द्विविधः। इतरसम्बन्ध अवच्छिन्नः विशेषणविशेष्यभावः, इतरसम्बन्ध अनवच्छिन्नः विशेषणविशेष्यभावः। यत्र तु इतरसम्बन्ध अवच्छिन्नः विशेषणविशेष्यभावः भवति तत्र तु षष्ठी भवति। उदाहरणार्थं राजा विशेषणं पुरुषः विशेष्यः, राज्ञः पुरुषः इत्यत्र राजा विशेषणं पुरुषो विशेष्यः इत्युक्तं भाष्ये। एवञ्च राजपुरुषयोर्मध्ये विशेषणविशेष्यभावः अस्ति। विशेषणविशेष्यभावस्तु सः सम्बन्धः न। इदानीं राजपुरुषयोः विशेषणविशेष्यभावव्यतिरिक्त स्वस्वामिभावरूपसम्बन्धः अपि वर्तते। अतः राजपुरुषः इत्यत्र यः विशेषणविशेष्यभावः वर्तते अयम् इतरसम्बन्ध अवच्छिन्नः, नाम इतरः यः सम्बन्धः इत्युक्ते कः, स्वस्वामिभावरूपसम्बन्धः। तादृशसम्बन्ध अवच्छिन्नः अयं विशेषणविशेष्यभावः, राजा विशेषणं पुरुषो विशेष्यः। एवञ्च विशेषणविशेष्यभावः द्विविधः, इतरसम्बन्ध अवच्छिन्नः अयं पूर्वमुक्तः।
एवमेव इतरसम्बन्ध अनवच्छिन्नः अपि द्वितीयः अस्ति, नीलोघटः इत्यस्ति। नीलोघटः इत्यत्र नीलघटयोः यः विशेषणविशेष्यभावः सः इतरसम्बन्ध अवच्छिन्नः न। अत एव अत्र तु नैयायिकाः वदन्ति अभेदः सम्बन्धः। नागेशः वदति इतरसम्बन्धः अनवच्छिन्नविशेषणविशेष्यभावः। एवञ्च यत्र इतरसम्बन्ध अवच्छिन्नविशेषणविशेष्यभावः भवति तत्र षष्ठी भवति। यत्र इतरसम्बन्ध अनवच्छिन्नविशेषणविशेष्यभावः भवति तत्र षष्ठी न भवति इति भेदः। तर्हि राहोश्चिरः इत्यत्र कथम् इत्युक्ते आरोपः अस्ति खलु, तत्रापि व्यपदेशोद्भावः उच्यते। व्यपदेशोद्भावः इत्युक्ते आरोपः एव। अतः स आरोपितभेदमूलकतया भेदः अस्ति चेदेव षष्ठी, आरोपितभेदः अस्ति चेत् षष्ठी न इति सूत्रात् अर्थः न लभ्यते। अतः आरोपितो वा भेदः अस्ति। सः भेदः कः इत्युक्ते अवयव अवयविभावः। अतः राहोश्चिरः इत्यत्रापि विशेषणविशेष्यभावः। राहुः विशेषणं, शिरः विशेष्यम् इति वक्तव्यम्। अयं विशेषणविशेष्यभावः इतरसम्बन्ध अवच्छिन्नः, अवयवावयविभावसम्बन्ध अवच्छिन्नः। वस्तुतः अवयवावयविभावः तत्र नास्ति, आरोपितम् इति चेत् तदन्यत्। किन्तु आरोपितो वा अनारोपितो वा यः इतरः अन्यः सम्बन्धः वर्तते तदवच्छिन्नः विशेषणविशेष्यभावः अन्यः। एवं इतरसम्बन्ध अनवच्छिन्नः विशेषणभावः अन्यः। नीलोघटः इत्यत्र इतरसम्बन्ध अनवच्छिन्नविशेषणविशेष्यभावः, राज्ञः पुरुषः इत्यादिषु इतरसम्बन्ध अवच्छिन्नविशेषणविशेष्यभावः इति भेदः अस्ति। एवञ्च षष्ठी तत्र प्रयुज्यते। एवञ्च सुप्सुपा इति समासः इत्यपि अगतकगतिः इति एवं व्याख्यातम् इति। द्वितीयपक्षात् तृतीये विशेषं दर्शयति लिङिति इति प्रभाकराङ्गीकृतमतेनेदम् नियोगाख्येन धर्मेण इति। यतः कार्यान्विते एव अयं भावनारूपः अर्थः भवति इति। लडादिषु लडाद्यन्ते भावनायाः अवाच्यत्वं वदतः मीमांसकादीन् प्रत्याह इत्युक्तं भूषणसारे। लडाद्यन्ते भावना न भवति इति, कृतिर्न भवति। कुतः? क्वचित् कुत्रचित् कर्तव्यता प्रतीतिः यत्र ज्ञायते तत्रैव भावना भवति। कर्तव्यता इति प्रतीतिः कुत्र भवति इत्युक्ते लिङ् लेट् लोट् तव्यप्रत्ययादिषु एव। नाम यत्र विधेयः अर्थः, विधिरूपः अर्थः भवति तत्रैव सः अर्थः प्रतीयते। कमाण्ड्, कमाण्ड् इत्युच्यते आङ्ग्ले विधिः इति। अतः तादृशः अर्थः यत्र भवति तत्रैव भावना वाच्या। केवल लडादिस्थले चैत्रः ग्रामं गच्छति इत्युक्ते तत्र कमाण्ड् किमस्ति? विधिः कः अस्ति? विधेयः कः अस्ति? विधिरूपः अर्थः नास्ति, क्रिया न विधीयते। अतः तादृशस्थले वाच्या न इति। अत एव कैयटेन लिङादि इति लिङ् पदं प्रयुक्तं। कुतः? तत्रैव विधिरस्ति। भृत्यादेः निकृष्टस्य प्रेरणं विधिः इत्युक्तम्। प्रवर्तना, प्रवृत्त्यनुकूलो व्यापारानुकूलो व्यापारः। तावदेव न, निमन्त्रणम् आमन्त्रणं तत्रापि प्रवृत्त्यनुकूलो व्यापारानुकूलो व्यापारः इति भवितुमर्हति। प्रवर्तनायां लिङ् इत्येव स्वचम् इति दीक्षितैरपि उक्तम्। अस्ति प्रवर्तनारूपम् अनुस्यूतं चतुर्ष्वपि तत्रैव लिङ् विधातव्यः किं भेदस्य विवक्षया न्यायव्युत्पादनार्थं प्रपञ्चार्थमथापि वा।
विद्यादीनाम् आदित्यश्चतुर्णाम् उपादानं कृतम् इत्यर्थे श्लोकाः उक्ताः तत्र। अतः वस्तुतः प्रवृत्त्यनुकूल व्यापारानुकूल व्यापाररूपेण प्रवर्तनारूपेण अत्र लिङ् विधातुं शक्यते। अतः सर्वेष्वपि अर्थेषु प्रवृत्त्यनुकूल व्यापारानुकूल व्यापारः। प्रवृत्त्यनुकूल व्यापारः प्रयोज्यकर्तरि भवति, नाम यः कार्यं करोति, यः प्रेष्यते तस्मिन् भवति। तदनुकूल व्यापारः तत्प्रयोक्तरि भवति। एवञ्च प्रभाकर अंगीकृतमतेन इदम् इति। तन्मते हि लिङ्गादीनाम् अपूर्वरूपं कार्यं वाच्यम्। अपूर्वरूपं कार्यं भावना इति उच्यते। तदेव च स्वस्मिन् पुरुषं प्रयुञ्जानां नियोगः इति उच्यते। अपूर्वरूपं कार्यं वाच्यं प्रमाणान्तरेण अप्राप्तम्। इदानीं नाम गच्छेत् इत्युक्ते इदानीं गन्तव्यमेव इति यत् प्रेरणा, या प्रेरणा वर्तते सः अर्थः इति उच्यते। नियोगः तदेव च स्वस्मिन् पुरुषं प्रयुञ्जानं नियोगः इत्युच्यते। सः एव नाम तत् कार्यमेव प्रयुञ्जानं पुरुषं नियोगः इति उच्यते। तत् कार्यमेव नियोगः, स एव धर्मः। तेन प्रयुज्यते आक्षिप्यते इति कर्मल्युडन्तः प्रयोजनशब्दः। स च असाधुनिवृत्तिरूपः नियमः। असाधुभ्यः साधुशब्दानां पृथक्करणम्। ततश्च एते साधुशब्दाः ते अपशब्दाः। गवादयः एव साधवः, गाव्यादयः असाधवः। गौः इत्यादयः साधवः, गाव्यादयः असाधवः इति भेदज्ञानं भवति। तदानीम् असाधुभ्यः निवृत्तिर्भवति। अयं नियमः। धर्मप्रयोजनः इति षष्ठी समासः। एवञ्च द्वितीये धर्मफलकः नियमः इत्यर्थः। द्वितीयवाक्ये धर्मार्थः नियमः इत्यर्थः। तृतीये धर्मप्रयोज्यः इत्यर्थः इति भेदः। द्वितीयधर्मफलकः नियमः इति धर्मं फलयति। एवं तृतीये तु धर्मप्रयोज्यः, धर्मेण प्रयोज्यः। प्रयोज्यत्वं जन्यजन्यजन्य उभयसाधारणम्। केचित्तु धर्माय नियमः इत्यनेन प्रत्यवायपरिहाररूप किमस्ति प्रत्यवायपरिहाररूप धर्मार्थाय नियमः असाधु प्रयोगे अधर्मोत्पत्तेः इत्याहुः इति अन्ते उच्यते। धर्माय नियमः इत्यनेन प्रत्यवायपरिहाररूप धर्मार्थाय नियमः। प्रत्यवायः भवति इत्युक्ते कः आशयः? निष्कारणो धर्मषण्गो वेदोऽध्येयो ज्ञेयश्च इति उक्तं पूर्वम्। अतः निष्कारणतया तस्य अध्ययनं कर्तव्यम् इत्युक्तं चेत् इदं नित्यं कर्म। अतः नित्यं कर्म न क्रियते चेत् प्रत्यवायः। अतः शास्त्रेण धर्मनियमः इत्युक्ते यदि शास्त्राध्ययनं न क्रियते तदानीं प्रत्यवायः भवति। अतः प्रत्यवाय परिहारजनकतया अत्र नियमत्वम् उच्यते। यतः नित्यकर्म न क्रियते चेत् सन्ध्यावन्दन अननुष्ठाने प्रत्यवायः इति उच्यते। अतः असाधुशब्दप्रयोगे अधर्मोत्पत्तेः। असाधुशब्दप्रयोगं कदा करोति इत्युक्ते शास्त्राध्ययनं न करोति चेत् असाधुशब्दप्रयोगं करोति। अतः ततः निवृत्तिः अत्र विवक्षिता इति।
अतः प्रत्यवाय परिहार रूप धर्मार्थाय नियमः धर्मनियमः। धर्मार्थो नियमः इत्यनेन धर्मस्य यज्ञादेः अङ्गभूतः इत्यर्थः। धर्मार्थः नियमः इत्यनेन धर्मस्य यज्ञादेः यागादिरेव धर्मः इति तैरुच्यते। अयं धर्मशब्दः बहुषु अर्थेषु प्रयुज्यते। धर्मः धर्मी इत्यत्र अन्यः, एवं यागजन्यः अन्यः, यागादिरेव धर्मः इत्यपि तैरुच्यते। एवं प्रकृते तु धर्मस्य यज्ञादेः यज्ञादिः यः धर्मः अस्ति तस्य अङ्गभूतः इत्यर्थः अयं नियमः इति। कुतः नानृतं वदेत् इति क्रत्वङ्गवाक्येन क्रतुवैगुण्यस्य बोधनात्। नानृतं वदेत् इति क्रत्वङ्गवाक्यं वर्तते। नागेशमते तद्वाक्यद्वयमस्ति इति। क्रत्वङ्गतया एकं वाक्यं वर्तते, अनारभ्याधीततया एकं वाक्यं वर्तते, नानृतं वदेत् इति अयं वदति। मीमांसकाः प्रष्टव्याः तथा वाक्यद्वयमस्ति न वा इति। नागेशेन तु तथा व्याख्यातम्। अत एव क्रत्वङ्गवाक्येन क्रतुवैगुण्यस्य इति कथयन् अस्ति। नानृतं वदेत् इति अनारभ्याधीतवाक्यं तु पुरुषार्थतया उच्यते। नाम क्वचित् यागविशेषादौ न, सर्वत्र अनृतवचनं न कर्तव्यम्। नानृतं वदेत् इति क्रत्वङ्गवाक्येन क्रतुवैगुण्यस्य बोधनात्। अनृतं कथं भवति इत्युक्ते यस्मिन् अर्थे यः शब्दः साधुत्वेन अन्वाख्यातः व्याकरणेन, सः शब्दः अन्यस्मिन् अर्थे प्रयुज्यते चेत् तदानीम् इदमपि अनृतमेव। इदमपि अनृतमेव भवति चेत् एतद्बुद्ध्या, नाम अन्यं शब्दम् अन्यस्मिन् अर्थे प्रयुङ्क्ते चेत् क्रतुमध्ये, तदानीं क्रतुः विगुणः इति वदन् अस्ति। क्रतुवैगुण्यस्य बोधनात् नानृतं वदेत्। अत एव कर्तरि तिप्रत्ययः भवति इति व्याकरणेन उक्ते सति कर्तरि तिङ् प्रत्ययः भवति इति व्याकरणेन उक्ते सति भावनायां तिङ् प्रत्ययः भवति अथवा कृतौ तिङ् प्रत्ययः भवति इति बुद्ध्या प्रवर्तन्ते चेत् इदमपि अनृतवदनमेव। अतः एतद्बुद्ध्या यदा अनुष्ठानं क्रियते तदानीं क्रतुः विगुणः भवति इत्यपि प्रपञ्चितं भूषणसारे। धर्मप्रयोजनः नियमः इत्यनेन एकः शब्दः इति श्रुतेः नियमादृष्टं पुरुषार्थकारं सूचितम् इत्याहुः। धर्मप्रयोजनः इत्युक्ते एकः शब्दः इति श्रुतिः वर्तते। एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इति। श्रुतेः नियमादृष्टं पुरुषार्थकरं सूचितम् इति। नियमादृष्टम् इत्युच्यते। यतः इदमपि अदृष्टं सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इत्युक्ते नैवापूर्वम्, अदृष्टं नाम अपूर्वम् इति। तद् व्याकरणाध्ययनेन अपूर्वं जायते, तद् नियमापूर्वम् इति। उत्पत्तिविधिः नियमविधिः परिसंख्याविधिः इति उच्यते। तत्र नियमापूर्वः इति उच्यते। नियमविधिः साधुशब्दाः एव प्रयोक्तव्याः, तेनैव धर्मः इति नियम्यते, अपशब्देन न। परिसंख्या इति उच्यते चेत् अन्य निवृत्तिमात्रं बोध्यते। अपशब्द निवृत्तिमात्रं बोध्यते चेत् तर्हि नाम अपशब्दप्रयोग निवृत्तिमात्रं बोध्यते चेत्
तर्हि साधुशब्दप्रयोगः कर्तव्यः इति कथं ज्ञायते? पञ्चेतरपञ्चनखाः न भोक्तव्याः, तर्हि के भोक्तव्याः? तन्नोक्तं तत्र। इतर अन्य निवृत्तिमात्रबोधकं वाक्यं तत्। तद्वत् अपशब्दप्रयोगः न कर्तव्यः इति मात्रं बोध्यते चेत् तर्हि साधुशब्दप्रयोगः कर्तव्यः इति कथं भवति? अतः तत्र नियमविधौ कर्तव्यतापि भवति। परिसंख्यायां तु निवृत्तिमात्रं, नियमविधौ तु कर्तव्यता प्रतीयते। अपि च नियमशास्त्राणां विधिमुखेन प्रवृत्तिः इति पक्षे तत्र प्रवृत्तिरपि भवति। अतः साधुशब्दाः प्रयोक्तव्याः इत्यपि लभ्यते। अतः साधुशब्दप्रयोगेणैव धर्मः। अतः तत्र पुरुषार्थकरं नियमापूर्वं सूचितम् इति केचित् वदन्ति इत्युक्तम्। यथा लौकिकवैदिकेषु इत्यत्र अस्ति। इदानीं मूलम्। यथा वैदिकेषु प्रियतद्धिताः दाक्षिणात्याः, यथा लोके वेदे च इति प्रयोक्तव्ये यथा लौकिकवैदिकेषु इति प्रयुञ्जते दाक्षिणात्याः। अथवा युक्त एव तद्धितार्थः, यथा लौकिकवैदिकेषु च कृतान्तेषु। लोके तावत् अभक्ष्यः ग्राम्यकुक्कुटः अभक्ष्यः ग्राम्यसूकरः इत्युच्यते। भक्ष्यं च नाम क्षुत्प्रतीघातार्थम् उपादीयते। शक्यं चानेन श्वमांसादिभिरपि क्षुत्प्रतिहन्तुम्। तत्र नियमः क्रियते इदं भक्ष्यम् इदम् अभक्ष्यम् इति। तथा खेदात् स्त्रीषु प्रवृत्तिर्भवति। समानश्च खेदविगमः गम्यायां चागम्यायां च। तत्र नियमः क्रियते इयं गम्या इयम् अगम्या इति। प्रियतद्धिताः यथा लौकिकवैदिकेषु धर्मेण नियमः क्रियते इत्युक्तं खलु, तदेव कथं ज्ञायते इत्यत्र दृष्टान्तः उच्यते। यथा लौकिकवैदिकेषु कृतान्तेषु दृष्टान्तेषु। अन्तशब्दः निश्चयार्थे वर्तते, दृष्टान्तशब्दः निश्चयार्थे वर्तते, कृतान्तशब्दः अपि निश्चयरूपे अर्थे वर्तते। दृष्टान्तस्यापि पुरुषारम्भो निवर्तको भवति इति आद्यन्तोटकितौ इति सूत्रे। दृष्टान्तशब्देन दृष्टं दर्शनं तस्य अन्तः निश्चये सति भवति इति कृत्वा दृष्टान्तशब्देन निश्चयः उच्यते इति कैयटः। तत्र दृष्टं दर्शनम् इत्यत्र क्तप्रत्ययः भावे। वस्तुतः कर्मणि न्याय्यं, किन्तु व्यापारम् अविवक्षित्वा अकर्मकं कृत्वा ततः परं तस्य साधुत्वं वक्तव्यम्। दृष्टं दर्शनं तस्य अन्तः निश्चये भवति इति कृत्वा दृष्टान्तशब्देन। तद्वद् अत्रापि कथञ्चित् कृतान्तशब्दः अपि वक्तव्यः निश्चयः इति। प्रियतद्धिताः दाक्षिणात्याः। वार्तिककारः दाक्षिणात्यः इति। नायम् अपशब्दः, किन्तु ये लोकवेदयोर्भवाः अवयवाः ते लोकवेदशब्दाभ्याम् अभिधातुं शक्यन्ते। प्रेतद्धिताः इति उच्यते। वस्तुतः लोके वेदे इति वक्तव्ये, यथा लोके वेदे च इति वक्तव्यम्। लोकतः शास्त्रप्रयुक्ते लोकतः अर्थप्रयुक्ते शब्दप्रयोगे शास्त्रेण धर्मनियमः, यथा लोके च वेदे च इति वक्तव्यम्। किन्तु लौकिकवैदिकेषु इत्युक्तम्। तर्हि अयम् अपशब्दो वा इति चेत् नायम् अपशब्दः। किन्तु ये लोकवेदयोर्भवाः अवयवाः शब्दरूपाः लोकवेदशब्दाभ्याम् अभिधातुं शक्यन्ते। आधाराधेयभावकल्पनया तु तद्धितप्रयोगः प्रेतद्धितत्वनिमित्तः।
आधाराधेयभावः अत्र उच्यते। अवयवाः आधारः, अवयवी आधेयः इति शास्त्रे उच्यते। आधाराधेयभावः यथा कश्चित् वनस्पतयः इति प्रयुज्यते, कश्चित् वानस्पत्यम् इति समूहप्रत्ययान्तः। वनस्पतीनां समूहः, कस्य समूहः इत्यत्र प्रत्युत्तरपदत्वात् ण्यः, अतः वानस्पत्यम्। कश्चित् वनस्पतयः इति प्रयुज्यते। एवमेव अत्र प्रीतद्धिताः इत्युक्तम्। इत्युक्ते तत्र विद्यमानाः अवयवाः सन्ति, तेषाम् अवयवानां सः अवयवी समुदायः भवति। तदानीं तस्य आधारत्वं समुदायस्य एतेषाम् आधारत्वं समूहे विद्यमानः। अतः लौकिकवैदिकेषु लोके वेदे यथा वर्तन्ते तथा अथवा युक्त एव तद्धितार्थः। नात्र अवयवविभागः वर्तते। किं तर्हि इत्युक्ते वेदलोकव्यतिरिक्तः सिद्धान्तः शब्दार्थो भवरूपः इत्यर्थः। वेदलोकव्यतिरिक्तः सिद्धान्तः शब्दार्थः भवरूपः, तत्र भवः इत्यत्र उच्यते। अतः लोकवेदयोर्भवः लौकिक वैदिकौ, लौकिकः वैदिकः। सः कथम् इत्युक्ते लोकवेदव्यतिरिक्तः सिद्धान्तः। कृतान्तः इत्यनेन सिद्धान्तः इत्यर्थः, निश्चयः इत्यर्थः पूर्वमुक्तः। लौकिकः स्मृत्युपनिबद्धः, वैदिकः श्रुत्युपनिबद्धः। अतः लोके वेदे च एवं वर्तते। अभक्ष्यः ग्राम्यकुक्कुटः, अभक्ष्यः ग्राम्यसूकरः इति उच्यते। तदानीं किं ज्ञायते इत्युक्ते नियमः क्रियते, इदं भक्ष्यम्। अत्रापि नियमः क्रियते, इदं भक्ष्यम् इत्यर्थे तु नियमः, इदं न भक्ष्यम् इत्यंशे तु परिदासः। एवञ्च शक्यञ्चानेन श्वमांसादिभिरपि क्षुत्प्रतिहन्तुम्। अत्र शक्यञ्चानेन श्वमांसादिभिरपि क्षुत्प्रतिहन्तुम् इत्यत्र शक्यम् इति कथम्? क्षुत् इति स्त्रीलिङ्गे अस्ति, अतः शक्याचानेन श्वमांसादिभिरपि क्षुत्प्रतिहन्तुम् इति वक्तव्यम्। तर्हि शक्यम् इति कथम् इति वदन्नस्ति कैयटः। एतत् सामान्य नपुंसकम् इति। कुक्कुटाण्डवत्, कुक्कुटस्य अण्डम् इति उच्यते। कुक्कुटस्य अण्डम् इत्युक्ते तत्र सामान्ये नपुंसकम् इति व्यवह्रियते। वस्तुतः अण्डं कुक्कुट्याः भवति, कुक्कुटस्य न भवति। एवं तत्र तु कुक्कुट्यादीनाम् अण्डादिषु इति वार्तिकमस्ति, किन्तु सामान्ये नपुंसकम् इति तत्र कुक्कुटजातिसम्बन्धः एव विवक्षितः इति उच्यते। अतः सामान्ये नपुंसकम् इति उच्यते। कैटः वदन्नस्ति, शकेः कर्मसामान्ये लिङ्गसर्वनाम नपुंसकयुक्ते कृत्यप्रत्ययः शक्यम् इत्यत्र। लिङ्गसर्वनाम इति उच्यते। लिङ्गसर्वनाम इत्युक्ते नपुंसकलिङ्गम्। यतः नपुंसकलिङ्गं सर्वमर्थं बोधयति। ततः शब्दान्तरसम्बन्धात् उपजायमानं स्त्रीत्वं बहिरङ्गत्वात् अन्तरङ्गसंस्कारं न बाधते इति शक्यं क्षुत् इत्युक्तम्।
शक्या क्षुत् इति वक्तव्यम्, किन्तु शक्यं क्षुत् इत्युक्तम्। नाम आदौ तत् लिङ्गसर्वनाम नपुंसकलिङ्गेन शक्तिविषयतया विद्यमानः पदार्थः कर्मणि सः पदार्थः उक्तः शक्यम् इत्यनेन, किन्तु तच्छक्तिविषयः क्षुत् इति अनन्तरं तत्सम्बन्धः कल्पितः। कल्पितश्चेदपि पूर्वं कृतः यः संस्कारः सः न प्रवर्तते। अत एव परिनिष्ठितस्य पदस्य पदान्तरसम्बन्धे गौर्वाहीकः इत्यादौ गौणत्वप्रतीतिः। गौणत्वप्रतीति गौण नाम गौणत्वं कदा ज्ञायते इत्युक्ते पदान्तरसमुपीयः। अतः प्रातिपदिकसंस्कारवेलायाम् इत्युक्ते गौः इत्यत्र गोत्वमस्ति इति कृत्वा एव गोतोऽणिति इत्यनेन निद्वद्भावः वृद्धिः एतत् सर्वं समाप्यते गौः। ततः परं वाहीकः इत्युक्तम्। ओहो अयं वाहीकः इत्युक्ते अत्र गोत्वं नास्ति इति इदानीं बाधज्ञानम् आगतं चेदपि अन्तरङ्गत्वात् जातसंस्कारबाधा अयोगः इति। पूर्वं गोत्रनिमित्तीकृत्य तन्निमित्तकगोतोऽणित् इत्यादि कार्यं कृतम्। अन्तरङ्गः सः संस्कारः प्रवृत्तिनिमित्त जाति व्यक्ति लिंग संख्या कारकाणां क्रमिकोत्पत्तिः इति कृत्वा आदौ तत्तत् निमित्तमादाय तानि तानि कार्याणि क्रियन्ते। अतः गोत्रं तदाश्रय व्यक्तिः लिङ्गं संख्या कारकम् एतत् सर्वम् आश्रित्य गौः इत्युक्तम्। अनन्तरं वाहीकः इति यदा उक्तम् इदानीं यदत्र आधिक्यं स वाक्यार्थः पदार्थः न। वीरः पुरुषः वाक्यार्थः। एवमपि पदान्तरसमभिव्याहारे अत्र गौणत्वं प्रतीयते। अतः अन्तरङ्गत्वात् जातसंस्कारबाधा न भवितुमर्हति। तद्वदत्रापि शक्तिविषयतया लिङ्गसर्वनाम नपुंसकलिङ्गेन आदौ शक्तिविषयः इति सामान्यतः शक्यम् इत्युक्तम्, किन्तु सः शक्तिविषयः क्षुद्रूपः इति यदा उच्यते क्षुत् इत्येतद्रूपः इति यदा ज्ञातं तदानीं स्त्रीत्वं पश्चात् ज्ञायते चेदपि अयं वाहीकः इति पश्चात् ज्ञायते चेदपि तर्हि वाहीके गोत्वं नास्ति। वाहीकः नाम रेसिडेंट ऑफ पंजाब इति उच्यते। वामन शिवरामन् आप्टे इति। अतः अयं वाहीकः इत्युक्ते गौः न, तर्हि गोतोऽणित् इति निद्वद्भावः वृद्धिः इदं सर्वं न भवति इति इदानीं वक्तुं न शक्यते। कुतः अन्तरङ्गत्वात् सः संस्कारः जातः। तद्वदत्रापि शक्तिविषयतया सामान्य नपुंसकम् इति कृत्वा आदौ नपुंसकलिङ्गं निमित्तीकृत्य तत्र सुप्रत्ययः आदेशः एतत् सर्वं कृतं शक्यम् इति। अनन्तरं क्षुत् इत्यनेन सह सम्बन्धः अस्ति चेदपि अन्तरङ्गत्वात् जातसंस्कारस्य बाधः न भवति। अतः शब्दान्तरसम्बन्धात् उपजायमानमपि स्त्रीत्वं शक्तिविषयः कः इत्युक्ते क्षुत् इति उच्यते। तर्हि शक्या इति वक्तव्यं खलु इति चेत् जायमानमपि स्त्रीत्वं बहिरङ्गत्वात् तद् स्त्रीत्वं बहिरङ्गं वर्तते पदान्तरगम्यन्त। अतः अन्तरङ्गसंस्कारं न बाधते। अतः शक्यं क्षुत् इत्युक्तम् इति। यदा तु पूर्वमेव विशेषविवक्षा तदा शक्या क्षुत् इति भवत्येव। एवं न आदावेव अहं शक्तिविषयः इत्युक्ते शक्तिविषयस्य शक्तिविषयत्वेन इति न किं रूपत्वेन इति चेत् तत् क्षुत्वेन इति यदा विशेषविवक्षा क्रियते तदानीं तु शक्या क्षुत् इति शक्याचानेन क्षुत् इति वक्तुं शक्यते। शक्याचानेन श्वमांसादिभिरपि क्षुत् प्रतिहन्तुम् इति वक्तुं शक्यते।
यदा तु प्रतिघातस्यैव क्षुत्कर्म शकेस्तु प्रतिघातः तदा क्षुधं प्रतिहन्तुं शक्यम् इति भवति। यदा तु प्रतिघातस्यैव क्षुत्कर्म शकेस्तु प्रतिघातः प्रतिहन्तुम् इति प्रतिहननं शक्यम् इति इदानीं वक्तव्यम्। तुमुन्नादयः ये वर्तन्ते ते भावार्थ एव भवन्ति। धात्वर्थ अनुवादकाः ते प्रत्ययाः तुमुन् क्त्वा णमुल् एते सर्वेपि। अतः प्रतिहन्तुम् इत्युक्ते प्रतिहननम् इति। एवञ्च शकेः प्रतिहननं कर्म न प्रतिहननं शक्यम्। प्रतिहनने क्षुत्कर्म नाम क्षुत्कर्मक प्रतिहननकर्मक शक्तिः। यथा मृगो धावति पश्य इत्यत्र धावनक्रियायां मृगः कर्ता किन्तु धावनं दर्शनक्रियायां कर्म। तद्वदत्र प्रतिहननक्रियायां क्षुत्कर्म क्षुत् प्रतिहननक्रियायां कर्म क्षुत्कर्मक प्रतिहननम् तथा प्रतिहननकर्मक शक्तिः धात्वर्थः एव उक्तः तावत्। तादृशशक्तिविषयः कर्मणि प्रत्ययः तदा क्षुधं प्रतिहन्तुं शक्यम् इति भवति इति आयम् उक्तवान्। किन्तु इयं रीतिः सम्यक् न इति नागेशः वक्ष्यति। नाम अन्ते तृतीयं क्षुधं प्रतिहन्तुं शक्यम् इति यदुक्तम् एतत् न भवति इति नागेशः वदति। अत्र भूयान् विचारः अस्ति, समीचीनः विचारः अस्ति। तं विचारं वयं श्वः पठामः उद्योते। तथा खेदादिति खेदः इत्युक्ते दुःखम् इति उच्यते सामान्यतः। वस्तुतः खेदः नाम अत्र कामः विवक्षितः, इच्छा। खेदात् स्त्रीषु प्रवृत्तिर्भवति। खेदयतीति खेदः रागः। इन्द्रिय नियम असामर्थ्यं वा खेदः। इन्द्रिय नियम असामर्थ्यं भवति चेत् तदानीं खेदः भवति, रागः भवति। इन्द्रियाणि यदि नियन्तुं शक्नोति तदानीं रागः न भवति। एवञ्च तत् नियम अनियमाभ्यां प्रवृत्तिनिवृत्ति भवतः। तत्रापि नियमः क्रियते। तं विषयं श्वः पठामः। एवं तत्र तुमुन् विषये कथम् इति साध्यक्रिया अपेक्षते इति कश्चन विचारः नागेशेन अभूतपूर्वः उच्यते। तं श्वः पठामः। अस्तु। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्।
शारदा